वृत्तं वच्मि सत्यं वच्मि अवत्वमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानम् अवशिष्यम् अपश्चातात् अपुरस्तात् अवत्तरातात् अवदक्षिणातात् अवचौद्वातात् अवद्धरातात् सर्वमा पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द विद्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदिदं तत्त्वजायते सर्वजगदिदं तत्तिष्ठति सर्वजगदिदं त्वयमेष्यति सर्वजगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मगुरुस्वरूपं गणाधिपुरम् उच्चार्य वर्णादि तदनन्तरम् अनुस्वार परतरा अर्धेन्दुर्सितं तारेण्यरुद्धं एतत्त्वमनस्वरूपं गकार पूर्वरूपं अकार मध्यरूपं अनुस्वार शान्तिरूपं बिन्दरूपं नाद संधानं संहिता संधिः सैषा गणेश विद्या गणक ऋषिः निचृत गायत्री छन्दः गणपति देवता ओम गणपतये नमः ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमंकुशधारिणं रदं च वर्धमस्ते बिभ्राणं मुषकध्वजं रक्तलम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानं विक्तांगं रक्तपुष्पेषु पूजितं भक्तानुकंपिनं देवजगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादि प्रकृते पुरुषात्मनम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः नमो व्रातपते नमो गणपते नमो सुग्रामस्थानां सकल कुटुम्बानां द्विपाद चतुष्पाद संहितानां क्षेम स्थैर्य आयुः आरोग्य ऐश्वर्य अभिवृद्धि प्राप्त्यर्थं समस्त अभ्युदयार्थं समस्त दुरितोप शान्त्यर्थं भूत प्रेत पिशाच शाकिनी डाकिनी राक्षस वेतालादि भय उपद्रव निरसनार्थं अप्राप्त लक्ष्मी प्राप्त्यर्थं प्राप्त लक्ष्मी चिरकाल संरक्षणार्थं आदित्यादि सकल ग्रह पीडा शांत्यर्थं आदिदैविक आदिभौतिक आध्यात्मिक त्रिविध ताप शमनार्थं तथा च श्री कुलदेवी श्री कुलदैवत श्री महासरस्वती अचंचल अभेद्य सेवा भक्ति सान्निध्य प्राप्त्यर्थं